श्रीदण्डायुधपाणि अष्टकं। यः पूर्वं शिवशक्तिनामक गिरिद्वन्द्वे हिडिम्बासुरानानीते फलिनीस्थलान्तरगते कौमारवेषोज्ज्वलः आविर्भूय घटोद्भवाय मुनये भूयो वरान् प्रादिशत् श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां श्रीमत्पुष्यरथोत्सवेन्नम दुग्धाद्यैः पदार्थोत्तमैः नानादेशसमागतै रगणितैर्यः कावडी संभृतैः भक्तौ गैरभिषेचितो बहुवरांस्तेभ्यो ददात्यादरात् श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां नानादिग्भ्य निजमहा वेशान्विता सुन्दरीः तासामेत्य निशासु यः सुमशरानन्दानुभूतिच्छलात् गोपीनां यदुना तवन्निजपरानन्दं तनोति स्फुटं श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां दुष्टानामिह भूतभावि भवतां दुर्मार्गसञ्चारिणीं कष्टाहृङ्कति जन्यकिलिम्बि विषवशाच्चिष्टप्रविध्वंसिनां शिक्षार्थं निजपाणिनोद्वहति यो दण्डाभिधानायुधं श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां पूर्वं तारकसञ्चकं संज्ञं दितिसुतं यः शूरपद्मासुरं सिंहास्यं च निहत्य वासवमुखान् देवान् जुगोपाखिलान् श्रीवल्यासहितश्च निस्तुलयशाः श्रीदेवसेन्यायुतः श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां यस्याङ्गस्थितरोम कूपनिकरे ब्रह्माण्डकोटिच्छटाः सौदाग्रस्तग वाक्षरन्ध्रिविचरत् पीलूपमा एव ताः लक्ष्यन्ते यमिदृग्भिरात्मनि तथा भूतस्वविश्वकृतिः श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां सद्यो जातमुखैश्च पञ्चवदनैः शम्भोः सहायकं मुखं पार्वत्या मिलितं विभाति सततं यद्वक्त्र षट्कात्मना तत्र दुक्षिवशत्त भेदविषय व्यक्त विज्वलाङ्गं वहन् श्रीदण्डायुधपाणिरात्तकरुणः पायात् स मां सत्यं ज्ञानमनन्तमद्वयमिति श्रुत्यन्तवाक्योदितं यद्ब्रह्मास्ति तदेव यस्य च विभोर्मूर्तेः स्वरूपं विदुः योगीन्द्राविमलाशया ह्यदि निजानन्दानुभूत्युन्नताः श्रीदण्डायुधपाणिरात्तकरुणः पायात् स माम् इदं श्रीफलिनीदण्डायुधपाण्याष्टकस्त्वं पठतामाशु सिद्ध्यन्ति निखिलाश्च मनोरथाः इति श्रीदण्डायुधपाणि अष्टकम्।